हरि ओम नमस्कारः सर्वेषां सुप्रभातम् गीतामृतश्रुतिवर्गे सर्वेषां स्वागतम्। अधुना वयं गीतामृतश्रुतिवर्गस्य आरम्भं कुर्मः। अहं प्रार्थनया वर्गस्य आरम्भं करोमि। या गुञ्जेन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्याधकारापहाम् हस्ते स्फाटिकमालिका विदधति पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। इदानीं चतुर्थ अध्यायस्य श्लोकान् वदति पद्मावती भगिनी, अनुवदति मीनु भगिनी। वयं सर्वे म्यूट् मध्ये अनुवदामः। वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ चतुर्थोऽध्यायः। अथ चतुर्थोऽध्यायः। अथ चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। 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 योगसन्न्यस्तकर्माणम्। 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 ज्ञानसञ्छिन्नसंशयम्। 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 आत्मवन्तं न कर्माणि। आत्मवन्तं न कर्माणि। आत्मवन्तं न कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय।
निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतम् हृत्स्थं ज्ञानासिनात्मनः हृत्स्थं ज्ञानासीनात्मनः हृत्स्थं ज्ञानासीनात्मनः चित्वैनं संशयं योगम् चित्त्वैनं संशयं योगम् चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत आतिष्ठोत्तिष्ठ भारत आतिष्ठोत्तिष्ठ भारत ॐ तत्सत् ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु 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 ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यासयोगो नाम ज्ञानकर्म संन्यासयोगो नाम ज्ञानकर्म संन्यासयोगो नाम चतुर्थोऽध्यायः चतुर्थोऽध्यायः अधुना श्रीमद्भगवद्गीता प्रवचनार्थम् अहं श्रीराम महोदयं प्रार्थयामि। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गतवर्गे तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया इति श्लोकं वयं दृष्टवन्तः। अस्य श्लोकस्य तात्पर्यं किम् इत्युक्ते एषः जीवः संसारतापेन यदा तपति ईश्वरं स्मृत्वा रोदिति तदा ईश्वरः किं करोति इत्युक्ते सः ईश्वरः सद्गुरोः रूपेण पुरतः आगच्छति। आगत्य किं करोति इत्युक्ते बहिर्मुखतया अटतः मनसः आत्मोपदेशेन अन्तर्मुखं कृत्वा अन्तः पश्यतु, अन्तः एव पश्यतु, अन्तः यत् अहम् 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 इति नर्तनं कुर्वत्तस्ति सः एव ईश्वरः इति सूचनां ददाति। अन्त एव पश्यतु इति सूचनां ददाति। अन्तः पश्यतु इति सूचयित्वा
किं करोति इत्युक्ते एषः जीवः यदा अन्तर्मुखः भवति तदा एषः बहिः विद्यमानः गुरुः तस्य अन्तः प्रविशति। अन्तः विद्यमानं तत् गुरुतत्त्वमेव अन्तर्मुखं यत् मनः जातं तत् आकर्षति, हृदये आकृष्य स्थापयति। अत्र एतत् त्रयमपि एकमेव वस्तु, एकं वस्तु एव रूपत्रयं स्वीकृत्य प्रकाशते। तदेव वयम् ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने इति वदामः। ईश्वरः गुरुः आत्मा इति एतत् त्रयमपि एकमेव अस्ति। एवं एषः जीवः यदा साक्षात्कारं प्राप्नोति तदा अहं भिन्नः गुरुः भिन्नः इति भावः एव अपगच्छति। गुरुः एव अहं। जीसस् क्राइस्ट् यथा उक्तवान् I and my father are one इति। येषां यथार्थः ज्ञानानुभवः जातः तेषां गुरोः च भेदः एव नास्ति, ऐक्यमेव। सः व्यक्ति एव नास्ति, गुरुः एव अस्ति। गुरोः कृते स्वत्वविलोपः कृतः। गुरुः एव हृदये आत्मरूपेण प्रकाशते। अनेन भावेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। ज्ञानिनः तत्त्वदर्शिनः अस्माकम् अन्तः एव ते ईश्वरं प्रदर्शयन्ति। रमणमहर्षेः समीपम् एकः पृष्टवान्, मोरिस् फ्रीड्मैन् इति एकः विदेशीयः। सः पृष्टवान्, इस् गाड् ए पर्सन् इति पृष्टवान्। ईश्वरः एक व्यक्तिः वा इति, इण्डिविजुवल् वा इति। वयं पुराणकथासु एवमेव पश्यामः खलु, व्यक्तिरूपेण। सः पृष्टवान्, इस् गाड् ए पर्सन्। आश्चर्यरूपेण महर्षिः किम् उत्तरं दत्तवान् इत्युक्ते, यस् ही इस् अ पर्सन्, आम् ईश्वरः व्यक्ति एव इति। एतस्य आश्चर्यं जातं। तदा रमणमहर्षिः योजितवान्, ही इस् दि फस्ट् पर्सन् इति। फस्ट् पर्सन् इत्युक्ते किं, वयं किं वदामः, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः खलु। उत्तमपुरुषः इति फस्ट् पर्सन्, मध्यमपुरुषः इति सेकेण्ड् पर्सन्, प्रथमपुरुषः इति थर्ड् पर्सन्, एवं किल। अहम् इति फस्ट् पर्सन्, आङ्ग्लभाषायां फस्ट् पर्सन्, सेकेण्ड् पर्सन्, थर्ड् पर्सन् इति अस्ति। अहं, त्वं, सः। आङ्ग्लभाषायां फस्ट् पर्सन् ऐ किल, सेकेण्ड् पर्सन् यु, थर्ड् पर्सन् हि, एवमस्ति। संस्कृते वैयाकरणाः एकम् आश्चर्यं कृतवन्तः। वैयाकरणाः किं कृतवन्तः इत्युक्ते, प्रथमपुरुषः हि, मध्यमपुरुषः यु त्वम्, अहं तृतीयपुरुषः न, अथवा प्रधानपुरुषः न, उत्तमपुरुषः। उत्तमपुरुषः इति पदस्य व्याख्यानं द्रष्टव्यं चेत् अस्माभिः गीता द्रष्टव्या। गीतायां 15 अध्याये भगवान् उक्तवान्, उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयम् आविश्य बिभर्ति अव्यय ईश्वरः इति। अहम् इति तत्त्वमस्ति खलु, तत् परमात्मतत्त्वम्। अहम् इत्यस्य वास्तविकः अर्थः कः इति अन्विष्य पश्यामः चेत् सः परमात्मा एव। अहम् इति परमात्मनः भिन्नरूपेण अन्यरूपेण नास्ति। अहं कः इति अन्वेषणं कुर्मः चेत् अहङ्कारस्य स्थाने परमात्मतत्त्वं प्रकाशते। प्रकृति विकृति भिन्नः शुद्धबोधस्वरूपः
सदसदिदम् अशेषं भासयन् निर्विशेषः विलसति परमात्मा जाग्रदादिषु अवस्थासु ह्यहमहमिति साक्षात् साक्षिरूपेण बुद्धेः इति विवेकचूडामणौ शंकराचार्यः वदति। प्रकृति विकृति भिन्नः जडस्य प्रकृतेः तस्य कार्याच्च भिन्नरूपेण शुद्ध बोध स्वरूपतया यदा हृदये सदा हृदये जाग्रत् स्वप्न सुषुप्ति इति एतासु सर्वासु अपि अवस्थासु सर्वासाम् अवस्थानां साक्षिरूपेण विद्यमानः परमात्मा एव। तं परमात्मानं ज्ञानिनः उपदेक्ष्यन्ति समीपे प्रदर्शयन्ति। उपदेशः इति पदस्यैव उप समीपे दिशन्ति। समीपे इत्युक्ते कः अर्थः? इतोपि समीपे आगन्तुं न शक्यते। मोर नियरर देन युवर बॉडी, मोर नियरर देन युवर हार्ट, मोर नियरर देन युवर पल्स, मोर नियरर देन युवर प्राणः। सर्वापेक्षया समीपतमम्। इतोपि समीपं गन्तुं न शक्यते। एवं स्वं स्वस्मिन् स्वेन रूपेण स्वस्य बोधेन सह अहमेव गुरुरूपेण बहिरागत्य कार्यं करोति। तेषां कार्यं तदेव तदेव उपदेक्ष्यन्ति ते ज्ञानम्। तस्य ज्ञानेन किं प्रयोजनं? वयं पूर्वं दृष्टवन्तः खलु। गतवर्गे एकनाथमहाराजस्य कथां यदा वयं दृष्टवन्तः, गुरुः तस्य दृष्ट्या ज्ञानस्वरूपं, तस्य मरणं नास्ति। सः ज्ञानस्वरूपः गुरुः कदापि अभावं प्राप्तुं शक्नोति वा? तदा गुरुः ज्ञानस्वरूपः इति बोधः भवेत् इत्युक्ते सः अपि ज्ञानी स्यात्, तदा एव शक्यते। तदा गुरोः कृते सेवा इति केन भावेन? परमात्मसेवा इति भावेन। तदनन्तरम् एकनाथस्वामी वदति स्वस्य एकनाथी भागवते, गुरुसेवा का इति। पाकशालायां कार्यकरणं गुरुसेवा। गृहं सर्वं सम्मार्ज्य तम् अवकरं स्वीकृत्य बहिः यदा क्षिपति, गुरवे अर्पणम् इति क्षिपति चेत् तद् गुरवे अर्पणम् एव इति सः वदति। केवलम् अवकरक्षेपणं न, तद् गुरोः कृते समर्पणमेव। इतोपि एकं ज्ञानिनं वयं कुत्र द्रष्टुं शक्नुमः? गुरुसेवा इत्युक्ते गुरवे गुरोः कृते पूजा इति मात्रं सः न चिन्तितवान्। स्वस्य कुटुम्बजीवने, स्वस्य वैयक्तिकजीवने क्रियमाणं सकलमपि चलनं गुरुसेवा एव। तत् परिप्रश्नेन सेवया इत्युक्ते गुरोः केवलं पादमर्दनं, गुरवे भोजनदानं, गुरवे पर्सनली किमपि करोति चेदेव गुरुसेवा इति सः न चिन्तितवान्। यस्मै कस्मैचित् करोति चेदपि गुरुसेवा। सकल प्रपञ्चाय क्रियमाणा गुरुसेवा एव। तदा परिप्रश्नेन सेवया। एवं प्रश्नं पृच्छति चेत् ज्ञानिनः किं कुर्वन्ति इत्युक्ते उपदेक्ष्यन्ति। ते यत् ब्रह्मतत्त्वं सदा स्वहृदये अनुभवन्तः सन्ति, तस्य ब्रह्मतत्त्वस्य उपदेशं कुर्वन्ति, उपदेक्ष्यन्ति। वयं दृष्टवन्तः, उप इत्युक्ते समीपे, उपदेक्ष्यन्ति इत्युक्ते मुखेन वदन्ति इति अर्थः मात्रं न, ते प्रदर्शयन्ति, वस्तुनः प्रदर्शनं कुर्वन्ति। इट् इस् नाट् केवलम् ओन्ली सिम्पल् वर्बल् टीचिङ्ग्। कांश्चन शब्दान् सः बहिः त्यजति, तस्य अन्तः ये शब्दाः सन्ति तान् बहिः त्यजति, अस्माकं मस्तके आरोपयति इति न, उपदेक्ष्यन्ति। अस्माकम् अन्तः यद् वस्तु ज्वलति तत् वस्तु सद्गुरुः प्रदर्शयति।
भवतः अन्तः अस्ति, भवतः अन्तः एव अस्ति, अन्तः विद्यमानं गुरुं जागरयति। बहिः विद्यमानस्य गुरोः कार्यं कियत्पर्यन्तम्? अस्माकम् अन्तः विद्यमानस्य गुरोः जागरणपर्यन्तम् इति एषः श्लोकः बोधयति। अग्रिमश्लोकं पश्यामः। 35तमः श्लोकः वदामि, अनुवदामः। यज्ञात्वा न पुनर्मोहम्, यज्ञात्वा न पुनर्मोहम्, यज्ञात्वा न पुनर्मोहम्, एवं यास्यसि पाण्डव, एवं यास्यसि पाण्डव, एवं यास्यसि पाण्डव, येन भूतान्यशेषेण, येन भूतान्यशेषेण, येन भूतान्यशेषेण, द्रक्ष्यस्यात्मन्यथो मयि, द्रक्ष्यस्यात्मन्यथो मयि, द्रक्ष्यस्यात्मन्यथो मयि। यत् ज्ञात्वा न पुनः मोहम् एवं यास्यसि पाण्डव, येन भूतानि अशेषेण द्रक्ष्यसि आत्मनि अथो मयि। पदच्छेदः। यत् यदेकं वस्तु ज्ञात्वा न पुनर्मोहम् एवं यास्यसि। इदानीं भवान् रोदनं करोति खलु, दुःखं जायते खलु, इतः परं तत् दुःखं भवतः न भवति। यस्य ज्ञानेन इतः परम् अस्मिन् दुःखसमुद्रे भवान् न पतेत्, येन यस्य कारणेन भूतानि सर्वेपि प्राणिनः आत्मनि द्रक्ष्यसि, स्वस्मिन्नेव पश्यति। तत् तत्त्वं ब्रह्मणि ईश्वरे परमात्मरूपेण मयि पश्यति। अहं जीवरूपेण न, परमात्मरूपेण, येन परमात्मसुखमेव अनुभूयेत, तादृशं ज्ञानं हे पाण्डव, हे अर्जुन, अहं भवते दत्तवान्। ज्ञानस्य कृते कः अधिकारी? ज्ञानस्य कृते कः अधिकारी? भगवान् किं वदति इत्युक्ते सर्वेपि अधिकारिणः एव। अधिकारिणः अन्वेषणं बहु कठिनम्। अधिकारिणः लक्षणम् एकमेव, यः आगत्य मम एतत् ज्ञानम् आवश्यकम् इति पृच्छति सः अधिकारी। यावद्वा उत्तमः भवतु सः, परन्तु आवश्यकम् इति भावः न आगतः चेत्, अन्नस्य क्षुधितं पात्रम् इति वदन्ति। भोजनदानाय कः पात्रं? पाकं कृत्वा वयं स्थापितवन्तः। यः आगच्छति अस्माकं पुरतः सः अत्यन्तम् उत्तमः सज्जनः, परन्तु तस्य बुभुक्षा एव नास्ति, उत्तम एव, तर्हि भोजनाय सः पात्रं न भवति। अन्यः कश्चित् आगच्छति, सः उत्तमः न, परन्तु कृपया भोजनं ददातु महोदय इति बुभुक्षया तिष्ठति। बुभुक्षा अस्ति इति पृच्छति चेत् तस्मै भोजनं दातव्यं वा न वा? एवञ्च ज्ञानाय कः पात्रम् इत्युक्ते, ज्ञानाय यः कम्पते, उच्चलितः भवति सः। भगवान् वदति तस्य बाह्यलक्षणानि मा पश्यतु इति वदति। एकः ज्ञानप्राप्त्यै उत्कण्ठितः आगतः वा, सः धूमपानं करोति वा, मद्यपानं करोति वा, ताम्बूलं चर्वति वा, सः सिनेमा पश्यति वा इति सर्वं भवान् मा पश्यतु। ह्यः पर्यन्तं सः एतत् सर्वं कुर्वन् आसीत्, अधुना तु अत्यन्तम् उत्कण्ठया आगतः,
दर्शनेनैव ज्ञायते तत् तस्य अन्तरङ्गे अत्यन्तम् उत्कण्ठा अस्ति परन्तु वास्तविक ज्ञानपिपासया एकः आगत्य स्थितः चेत् सः कथञ्चिदपि भवतु महापापी वा भवतु परमदुष्टः वा भवतु एतत् ज्ञानं श्रुत्वा सः श्वः गत्वा सिनेमा पश्यति चेत् पश्यतु किञ्चित् अनन्तरं यद् ज्ञानम् अन्तः प्रविष्टं तत् कार्यं करोति अतः एक लिमिट् अनन्तरम् अधिकारिलक्षणं पश्यन् अस्ति चेत् कस्मै अपि दातुं न शक्यते अतः भगवान् अत्र किं वदति इत्युक्ते अग्रिमश्लोकं पश्यामः 36तमः श्लोकः अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि हे अर्जुन अपि चेदसि सर्वेषाम् एक सन्देहः भवति ज्ञानं यदा स्वीकरोति तदा बहु सरलमिव भासते परन्तु एतत् ज्ञानं प्राप्तुं मम योग्यता अस्ति वा अन्तस्तात् आगच्छति एतद् मनः अस्ति खलु अस्मान् वञ्चयितुम् इति तिष्ठति बहुभ्यः जन्मभ्यः मनः वञ्चयति कथञ्चित् डीरेल् कारयति अस्मान् ट्राक् तः बहिः प्रेषयति पातयति मनसः कार्यं किम् एतत् सर्वमेव मनसः कार्यम् एतत् सर्वं मनः वदति अस्माभिः शक्यते वा मम योग्यता अस्ति वा मया कियत् पापं कृतमस्ति तदा भगवान् किं वदति इत्युक्ते अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सूपर्लेटिव् डिग्री पापकृत् पापकृत्तरः पापकृत्तमः सूपर्लेटिव् डिग्री मध्ये स्थापयित्वा भगवान् उक्तवान् सर्व पापकृत्सु महापापं भयंकरं पापं भवान् कृतवानेव भवतु पापकृत्तमः चेदपि सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि एकं ज्ञानाख्याम् एतां नौकाम् आरोहति चेत् वृजिनं पापं सन्तरिष्यसि भवान् तर्तुं शक्नोति हे भवान् किमपि कर्मानुष्ठानं मां सूचयतु तत्सर्वं करोमि भगवान् वदति प्लवाह्येते ह्यदृढा यज्ञरूपाः अष्टादशोक्तम् अवरं येषु कर्म एतच्छ्रेयो येभिमन्यन्ति मूढाः जरामृत्युं ते पुनरेवापि यन्ति मुण्डकोपनिषत् वदति तत्कर्म करोमि एतत् कर्म करोमि इति कर्मणः आश्रयं कुर्वन् भवति चेत् तद् कथम् इत्युक्ते भग्ननौकायां यात्राकरणमिव किञ्चित् दूरं गच्छति चेत् जलम् अन्तः आरोहति भवान् अपि निमग्नः भविष्यति अदृढाः दृढं नास्ति तत् तत्र आरोहणं करोति चेत् तदपि निमग्नं भवति भवन्तमपि पातयति समुद्रस्य तरणं करणीयं चेत् दृढा नौका आवश्यकी एका एव नौका अस्ति ज्ञानप्लवेनैव ज्ञानम् इत्येक प्लवः प्लवः नाम नौका पापविषये मा चिन्तयतु भवान् यत्किमपि पापं कृतवान् चेदपि भगवतः पुरतः शरणागतिं कृत्वा तस्मै ददातु न अहं रिपेर् कृत्वा भगवते शरणागतिं करोमि इति न चिन्तनीयं रिपेरिङ्ग् अस्माकं कार्यं नास्ति यथा स्मः तथैव हेण्ड् ओवर् करणीयं सः रिपेर् करिष्यति
शरणागतेः लक्षणमेव तत्। अस्माभिः रिपेरिङ्ग् कार्यार्थं न गन्तव्यं। यस्याम् अवस्थायां स्मः, यस्मिन् काले स्मः, तद्वदेव तस्मिन् लक्षणे एव तस्मिन् काले एव तस्मै अर्पयतु. लेट् हिम् रिपेर्, लेट् हिस् ग्रेस् फ्लो थ्रू यू and it will set everything right. भगवान् स्वयं वदति, हे भवान् स्वयं चिन्तयति अहं तद् रिपेर् करोमि, एतद् रिपेर् करोमि, सर्वं सम्यक् करोमि इति चेत् आजीवनं रिपेर् कर्तुं शक्यते. शुनकस्य पुच्छं ऋजुं कुर्मः इव आजीवनं कर्तुं शक्यते, कदापि समाप्तं न भवति. परन्तु सः कृपा प्रवाहः अन्तः यदा भवति, अन्तः यदा कृपा विलासः संजातः भवति, तदा अहविनाशमे all virtues will blossom within you. स्वयमेव अस्माभिः स्रष्टव्यं नास्ति. created virtue is a false virtue. अस्माभिः किमपि न कर्तव्यं, किमपि कर्तुमेव अस्माभिः न स्थातव्यं. भगवान् यथा स्थापयति तथा. एकः बालकः उक्तवान्, तस्य माता तम् उक्तवती, भवान् बहु चेष्टाः करोति, अतः अध्यापिका भवन्तं ताडयति, अतः भवान् एक कार्यं करोतु, ईश्वरस्य समीपं गत्वा प्रार्थनां करोतु. इतः परम् अहं कोलाहलं न कुर्यां, मम अध्यापिका मां न ताडयेत्, अहं मम मात्रा सह कलहं न कुर्यां, मम स्वभावं कृपया सम्यक् करोतु भगवन् इति. सः बालकः अपि एवमेव ईश्वरस्य पुरतः गत्वा प्रार्थनां करोति स्म, नेत्रं निमील्य. पञ्चवयस्कः बालकः नेत्रं निमील्य उपविष्टः, पुनः उत्थितः. कां प्रार्थनां कृतवान् इति माता पृष्टवती. बालकः वदति, भगवन् माता मां न तर्जयेत्, अहं मम मात्रा सह कलहं न कुर्यां, विद्यालयगमनसमये उत्तमबालकः भवेयम्, अध्यापिका मां न तर्जयेत्, तदर्थं भवान् मम अनुग्रहं करोतु इति. दिनद्वयं जातं, पुनरपि बालकः तथैव कलहं करोति, मात्रा सह युद्धं करोति स्म. माता पृष्टवती, भवानेव प्रार्थनां कृतवान् खलु, पुनः किमर्थम् एवं करोति इति. आम्, अहं प्रार्थनां कृतवान्, प्रार्थनां करोति चेत् भगवान् आगत्य मां सम्यक् कुर्यात्, परन्तु एवं सः मां सम्यक् न कृतवान् चेत् एषः बालकस्य व्यवहारः एव भगवतः प्रियः इत्यर्थः इति सः उक्तवान्. नो चेत् किं कर्तुं शक्यते, भगवता दत्तं चेत् पुनः मया रिपेर् न करणीयं. बालकः एवं एकं कार्यानम् एकस्मै दत्तं चेत् पुनः रिपेर् कृत्वा ददामि इति तस्य गृहस्य पुरतः गत्वा न स्थातव्यं. दत्तापहारः इति तस्य नाम. गोदानं कृत्वा अग्रिमदिने तेषां गृहं गत्वा किञ्चित् क्षीरदोहनं करोमि, ह्यः मया धेनुः दत्ता किल, अद्य किञ्चित् क्षीरदोहनं करोमि इति तिष्ठामः चेत् कथं भवेत्, एवं न स्थातव्यं. दत्तापहारः. अतः भगवतः कृते फुल्ली यू हैव टू हैंड ओवर. किमपि ततः मा स्वीकरोतु, सा एव शरणागतिः. ज्ञानं शरणागतिः उभयमपि समानमेव. ज्ञानस्य आश्रयं कृत्वा जीवतु, गुरोः शरणागतिं करोतु. तत् ज्ञानम् ईश्वरः उपदेक्ष्यति. You will be absolutely saved, protected. You will be made perfect. भगवान् भवन्तं परिपूर्णं करिष्यति. सर्वमपि कर्म ज्ञाने परिसमाप्यते इति उक्तवान् भगवान् किल. सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते. ज्ञानम् इति आत्मनः स्वरूपम्, आत्मसाक्षात्कारः. तेन कर्म परिसमाप्यते. परिसमाप्यते इत्युक्ते
पूर्णा आहुतिः पूर्णाहुतिः सर्वं पूर्णतया उपशान्तं भवति। तज्ज्ञानं कथं प्राप्तुं शक्यते? तस्य मार्गमेव भगवान् सूचितवान्। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। बाह्यविषयेभ्यः वैराग्यं प्राप्ताः ब्रह्मज्ञानिनः ये सन्ति तेषां समीपतः एतदात्मज्ञानं श्रोतव्यं। श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। स एव मार्गः। प्रथमं किं करणीयं? श्रवणं करणीयम्। अनन्तरं सम्यक् मननं करणीयं। मननं कृत्वा निदिध्यासितव्यः। स्वस्वरूपतया अन्तः स्पष्टता भवेत्। बहवः किं वदन्ति इत्युक्ते श्रवणसमये बहु सुखमस्ति, आनन्दलहरी इव आसीत्, अनन्तरं दिनद्वये एव तत् गतम् इति वदन्ति। किमर्थम् एवम् इत्युक्ते सत्सङ्गे जायमानेन सान्निध्यसुखेन तद्वयं त्यजामः। वस्तुतः सत्सङ्गे एकं सुखमस्ति। ब्रह्मविद्या यत्र उच्यते, यत्र अनुभवेन उच्यते, यत्र अनुभवेन श्रूयते, तत्र एकं सुखम् अस्ति एव। अस्माकमपि ज्ञानं विना मनः यदा उपशान्तं भवति तदा वयं स्वयमेव एकं सुखम् अनुभवामः। तेन सुखेन वयं किं कुर्मः? तत् तत्र त्यजामः। यद् श्रुतं तत् किञ्चिदपि अत्यक्त्वा रोमन्थनं करणीयम्। रोमन्थनम् इत्युक्ते धेनुः खादति, खादनानन्तरं कुत्रचित् गत्वा उपविश्य खादितं बहिः स्वीकृत्य पुनः चर्वति। रोमन्थनं। मननं करणीयं। रिफ्लेक्शन्। मननं कृत्वा तत् अस्मदीयं करणीयं। मननं करोति चेदेव तदा एव तद् अस्मदीयं भवति। मननेन तत् आत्मसात् करणीयं। मननं कीदृशमस्ति इत्युक्ते गुरुः वदति त्वमेव आत्मा। सः गुरोः अनुभवे विद्यमानः विषयः। शिष्यः किं करोति इत्युक्ते गुरोः अनुभवं स्वीकृत्य विचारं करोति। मननं नाम किं? वेदान्तमननं नाम किम्? इंटेलेक्चुअल थिंकिंग न, एकांते भूत्वा यदा नाम जपं करोति अथवा गायत्री जपं कुर्मः अथवा इष्टदेवता जपं यदा करोति जपसमये एव मनः किञ्चित् उपशान्तं शान्तं भवति। जपेन सह एव जपकरणसमये एव अन्तः अहं देहः न, अहं मनः न। एतदर्थम् आचार्याः शङ्कराचार्य एक लघु टैब्लेट् इव दत्तवन्तः श्लोकान्। मनोबुद्ध्यहङ्कार चित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहम्। एतत् सर्वं ट्यून् मध्ये स्थापयित्वा सीडी मध्ये कार्याने गमनागमने शृणुमः मात्रं न पर्याप्तम्। शृणोति चेत् दोषः न, परन्तु तद् केवलं गानाय नास्ति, साक्षात्कारः भवेत्। साक्षात्कारः भवेत् इत्युक्ते किम् आवश्यकं? मन्दम् अस्माकम् अन्तः अहं देहः न। मननेन अवगत्य देहरहिततया इव भवितव्यं लोके। किञ्चित् किञ्चित्। एकः महात्मा उक्तवान्, तस्य समीपं शिष्यः गत्वा पृष्टवान्, ध्यानार्थम् उपवेशनसमये मशकः दशति, मशकः दशति, मशकस्य ताडनं करणीयं वा न वा? एष एव प्रश्नः। सः किम् उत्तरं दत्तवान् इत्युक्ते मशकः वदति भवान् देहः न, भवान् देहः न इति।
भवान् किं करोति? ताडनेन किं निरूपयति? अहं देहः इति ताडयति इति उक्तवान्। देहभावस्य त्यागाय कश्चन परिश्रमः। मशकं निवारयति न निवारयति इति विषयः न, निवारयितुं शक्नुमः। तर्हि मशक दशतु इति अर्थः वा? कदाचित् अस्माकं शरीरे मशकदंशनम् एक उदाहरणं, परन्तु कदाचित् अस्माकं शरीरे अस्माकम् अपेक्षां प्रतीक्षां विना व्रणः जातः इति चिन्तयतु। वेदना जाता, असह्या वेदना जाता, तदा देहः अहं न इति बोधः उपकरोति। स बोधः कदा भवेत्? मननम्। एतन्निमित्तमेव मननम्। एकान्ते भूत्वा जपसमये वा ध्यानसमये वा एतत् अन्तस्तात् प्रवहेत्। मनसि कोपः यदा भवति तदा किं करणीयम्? एकान्ते भूत्वा न मनसि कोपः भवति, एषः कोपः अहं न, कोपः इति मयि जायमाना काचित् वृत्तिः, तदहं पश्यामि। कोपः इति दृश्यम्, अहं दृक् साक्षी। एवं साक्षिभावेन पृथक् तिष्ठति चेदेव कोपस्य बलं न्यूनं भवति। एवं जायमानाः सर्वेपि विकाराः मनसि एव सन्ति, न तु आत्मनि सन्ति। एषः बोधः, एष एव बोधः। एवं मन्दं मन्दं क्रमेण एकैकस्य पृथक्करणं कृत्वा निवारणं मननम्। एवं निरन्तरमननेन, यथा दध्नः दधि अस्ति, दध्नः मथनेन क्रमेण नवनीतम् उपरि आगच्छति, तथा आत्मानं रथिनं विद्धि। आत्मानं रथिनं कृत्वा आत्मानमरणिं कृत्वा प्रणवञ्चोत्तरारणिं ध्यान निर्मथनाभ्यासात् देवं पश्येत् निगूढवत्। श्रुति वदति देवः सर्वेषाम् अन्तः अस्ति, निगूढः अस्ति, हिडन्, गुप्तरूपेण तिष्ठति देवः। तं निगूढं देवं कथं द्रष्टुं शक्नुमः इत्युक्ते अरणिकाष्ठम् इति एकं वदन्ति। यागसमये अरणीः उपयोगं कुर्वन्ति। उपरि एकः अरणिः, अधः एकः अरणिः। अधः विद्यमानं दण्डम् अरणिकाष्ठं पादाभ्यां गृह्णाति। उपरि विद्यमानं दण्डं बलेन अधः विद्यमानस्य उपरि स्थापितम् एकः गृह्णाति। अन्यः तु किं करोति इत्युक्ते रज्ज्वा मथनं करोति। तदा द्वयोः दण्डयोः मध्ये घर्षणेन अग्निः भवति। एवमेव एषा प्रक्रिया अरणि द्वारा अग्निनिर्माण प्रक्रिया। एवमेव एतत् शरीरम् एकः अरणिः, प्रणवः अन्यः अरणिः, जपः इति अन्यः अरणिः। वयं यं जपं कुर्मः स एकः अरणिः। तेन वयम् अन्तः अस्माकम् अन्तः मथनं यदा कुर्मः अरुळ् ओळि मेवुम्। मरुवर कड़य अरुळ् ओळि मेवुम्। अरुणाचल अष्टकमहं पूर्वम् उक्तवान् खलु, तत्र एकं पदम् अन्तः आत्मविचाराख्यं मथनं यदा कुर्मः मरु अर कड़य अरुळ् ओळि मेवुम्। अत्र आत्मनः शरीरस्य च मध्ये यः बन्धः अस्ति मरु अर, तस्य बन्धस्य छेदनपर्यन्तं मथनं करणीयम्। हृदये कृपाप्रकाशः तदा सञ्जातः भवति। यावत् पर्यन्तं एषः कृपाप्रकाशः कृपाकटाक्षः भवेत् तावत् पर्यन्तं मथनं करणीयं। तस्यैव मथनस्य मननम् इति नाम। सः प्रकाशः एकवारम् अस्माकम् अन्तः आरब्धः भवति चेत् वयं प्रयत्नं कुर्मः इति चिन्तयामः चेदपि न शक्यते। मननसमये प्रयत्नः अस्ति। एकघण्टानन्तरं
एषः प्रयत्नकर्ता यः अस्ति सः अपगच्छति प्रयत्नकर्ता जनः गच्छति भक्ताः सामान्यतया गायन्ति नम्माழ்வார் वदति भगवान् प्राप्तव्यः भगवान् प्राप्तव्यः भगवान् प्राप्तव्यः इति प्रयत्नं कृत्वा भगवतः समीपं यदा गतं तदा भगवान् तं भक्तं स्वीकृत्य गीर्णवान् इति अनन्तरं एषः प्रयत्नकर्ता कुत्र अस्ति प्रयत्नकर्ता एव न शिष्यते सः प्रयत्नकर्ता गतः चेत् अनन्तरं निरन्तर अनुभूतिः तेषां कृते मेडिकेशन् किमपि न आवश्यकं साधना न आवश्यकी इन्फैक्ट् ते मेडिकेशन् कर्तुं न शक्नुवन्ति अनन्तरं यतः सः ध्यानकर्ता नास्ति अनन्तरं विद्यमानं किं सदा ध्यानमेव सदा आत्मानुभवः एव तस्य तृतीयसोपानं निदिध्यासनम् एषा स्थितिः परिश्रमेण न सा समाधिस्थितिः तत् निदिध्यासनं तीव्रं भवति चेत् सः निर्विकल्पसमाधिः निर्विकल्पः आत्मानुभवः भवति एवं काचित् अनुभूतिः भवेत् इत्युक्ते प्रथमं सोपानं किं महावाक्यानाम् इदानीं वयं गीतां शृणुमः तथा ब्रह्मविद्यायाः श्रवणं करणीयं श्रुतेः शतगुणं मननं विद्यात् आचार्याः विवेकचूडामणौ वदन्ति श्रवणापेक्षया शतगुणम् अधिकं मननं करणीयं मननानन्तरं सहस्रगुणं निदिध्यासनं करणीयम् अनन्तं निर्विकल्पकम् एवं कृतं चेत् अनन्तः निर्विकल्पसमाध्यनुभवः हृदये भवति तदा श्रवणं कृत्वा अस्माभिः एषा गीतामृतश्रुतिः वर्गः मात्रं न अस्माकम् अनुभवः केवलं श्रवणेन न समापनीयम् एवमेव उपेक्ष्य न गन्तव्यं तद् अस्माकं स्वरूपे भवेत् एवमेव तदेव उक्तं तद्विद्धि प्रणिपातेन प्रश्नं पृष्ट्वा अवगच्छतु प्रश्नं करोतु इत्युक्ते कोऽपि प्रश्नः करणीयः इति न प्रश्नं करोतु इति वदामः चेदेव अस्माकं भीतिः भवति एकवारं कमपि प्रश्नं पृच्छतु इत्युक्ते एकः पृष्टवान् कमपि प्रश्नं करोतु इति यदा उक्तं सः पृष्टवान् मम एक एव सन्देहः कः सन्देहः भगवान् एवं टर्न् कृत्वा अर्जुनाय उपदेशं करोति खलु भगवतः कटिवेदना न भवति वा इति एवं भगवतः विषये तस्य तादृशी कृपा जाता प्रश्नः प्रष्टव्यः इत्युक्ते अस्माकं साधनायाः कृते उपकारकाः स्युः प्रश्नाः सत्संगे मिलित्वा उपस्थित्या मन्दं प्रश्नाः अन्तस्तात् आगच्छेयुः प्रश्नः प्रष्टव्यः इति निर्बन्धेन अन्तस्तात् न आगच्छेयुः अन्तः विद्यमानानां सन्देहानां निवृत्त्यर्थं प्रश्नः परिप्रश्नेन सेवया तदवगन्तव्यम् एवं कृतं चेत् ज्ञानिनः ज्ञानम् उपदेक्ष्यन्ति तत्त्वदर्शिनः ज्ञानिनः हृदये यद् अनुभवन्ति तत् मुमुक्षुभ्यः साधकेभ्यः उपदेक्ष्यन्ति शङ्करविजये काश्चन घटनाः एवं सन्ति बहवः जनाः आचार्यैः सह वादार्थम् आगच्छन्ति तेषां समीपं शङ्करः पृच्छति भवतः पिता कः भवतः माता का केचन संस्काररहिताः अपि भवन्ति तेषां प्रश्नतः एव ज्ञायते केषाञ्चित् समीपम् आचार्याः किं वदन्ति इत्युक्ते भवता सह मया वार्तालापः एव करणीयः नास्ति भवान् गच्छतु तदा प्रश्नकर्ता बहुविधरीत्या प्रश्नं कर्तुं शक्नोति अहम् एतावत् पठितवान् इति प्रदर्शयितुं प्रश्नं कुर्वन्ति केचन नो चेत् यस्य समीपं प्रश्नं करोति तस्य किञ्चित् परीक्षां कृत्वा पश्यामः इति प्रश्नं पृच्छति खलु एवं विना गुरोः समीपे शिष्यस्य प्रश्नः इति विषयः वास्तविकतया तादृशबन्धः भक्तिबन्धः जातः चेदेव भवति प्रश्नकरणसमये एव विनयः भवति एवम् उपदेक्ष्यन्ति ते ज्ञानं तज्ज्ञानं सञ्जातं चेत्
भगवान् उक्तवान् यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव यम् आत्मानं जानाति चेत् पुनर्मोहं न यास्यसि तदनन्तरं वयं मोहसागरे न पतामः मोहः नाम कः देहाभिमानः एव मोहः यदहं न तत्र अहं भावना एव मोहः सर्वज्ञानानामपि आश्रयभूतस्य अहम् इत्यस्य स्वरूपस्य ज्ञानं विना अन्यविषयाणां बोधः एव अज्ञानम् अथवा मोहः अन्येषु विषयेषु वयं सर्वदा नासिकाप्रवेशं कुर्मः खलु स एव मोहः ज्ञानं विना अवस्थानापेक्षया अनात्मवस्तूनां ज्ञानमेव मोहः तस्मिन् अज्ञानसमुद्रे न पतनीयं चेत् आत्मा ज्ञातव्यः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव यस्मिन् आत्मा ज्ञातः चेत् किं यस्मिन् सर्वाणि भूतानि आत्मैवाभूत् विजानतः तत्र को मोहः कः शोकः एकत्वम् अनुपश्यतः यस्तु सर्वाणि भूतानि आत्मन्येव अनुपश्यति सर्वभूतेषु च आत्मानं ततो न विजुगुप्सते उपनिषद् वदति श्रुति वदति यस्मिन् सर्वाणि भूतानि आत्मैव अभूत् यस्य हृदये सर्वेपि प्राणिनः आत्मा एव प्रकाशेरन् सर्वभूतेषु च आत्मानं यः सर्वेषु भूतेषु आत्मानं पश्येत् तस्य कुत्रापि मोहः शोकः नास्ति एकत्वम् अनुपश्यतः जगत् समग्रतया ब्रह्मस्वरूपतया पश्यति जगत् समग्रतया परमात्मस्वरूपतया पश्यति एकत्वम् अनुपश्यतः तस्मिन्नेव अर्थे अत्र भगवान् वदति समग्रमपि जगत् आत्मस्वरूपतया पश्यति सर्वान् आत्मस्वरूपतया पश्यति चेत् कस्मिन्नपि द्वेषः न भवति खलु स्वकीयः इति भावः यदा भवति तदा स्वयमेव द्वेषादिकम् अपगच्छति स्वस्य प्रतिबिम्बं दृष्ट्वा कोऽपि द्वेषं करोति वा केचन चटकाः लघु लघु कुर्वि चटकाः दर्पणस्य पुरतः भूत्वा तत्र चञ्च्वा प्रहरन्तः भवन्ति स्वस्यैव रूपम् इति तेन जानन्ति शुनकाः दर्पणे विद्यमानान् शुनकरूपाणि दृष्ट्वा भषन्ति किल परन्तु काचित् महिला सुन्दरी एकदर्पणगृहं गच्छति तत्र अलङ्कारं सर्वं कृत्वा स्वस्यैव रूपम् अस्मिन् दर्पणे पश्यति तस्मिन् दर्पणे तत्र पश्यति विद्यमान सर्वदर्पणेषु स्वस्य रूपं दृष्ट्वा यथा आस्वादनं करोति एवमेव प्रपञ्चे येषु द्वेषं कुर्मः ते सर्वे वयमेव स्वस्यैव द्वेषं वयं कुर्वन्तः स्मः एतत् जानाति चेत् जगत् समग्रतया आत्मन्येवानुपश्यति ज्ञानचक्षुषा एव जगत् आत्मस्वरूपतया द्रष्टुं शक्यते ज्ञानम् इत्याख्यम् अंजनं लेपयति चेत् किं भवति जनकमहाराजः वदति ज्ञानं यदा प्राप्तं किम् अभवत् पूर्वमहं प्रपञ्चं पश्यन् आसम् इदानीं प्रपञ्चः न दृश्यते परमात्मा एव दृश्यते कुतश्चित् कौशलादेव परमात्मा विलोक्यते अस्मिन् विषये किं न अवगम्यते इत्युक्ते जनकमहाराजः वदति लोकः विलीनः जातः परमात्मा एव दृश्यते दृश्यमानं सर्वं भगवत्स्वरूपतया दृश्यते खलु इति वदति कुतश्चित् कौशलादेव कौशलं किमपि टेक्निक् अनेन कौशलेन दृश्यमानः प्रपञ्चः समग्रतया बोधमयरूपेण चैतन्यमयरूपेण ज्ञानमयरूपेण दृश्यते एषः अनुभवः गुरुवाक्यश्रवणेन भवति सिम्पल् साधना खलु पक्वजनानां कृते श्रवणं मात्रं पर्याप्तं ज्ञानस्य मात्रम् एकैव विषयः येषाम् अनुभवः अस्ति ते वदेयुः येषां बुभुक्षा अस्ति ते शृणुयुः श्रवणसमये एव अनुभूतिः भवति अनुभूतिः न जाता वा मननं करणीयं मननेनापि अनुभूतिः न जाता वा
चित्तशुद्धिः न जाता। चित्तशुद्ध्यर्थं भगवान् अस्मिन्नेव अध्याये यान् यज्ञान् उक्तवान् ते यज्ञाः करणीयाः। ते यज्ञाः अपि ज्ञानं यच्छन्ति वा? ज्ञानं न दद्युः। यज्ञाः चित्तशुद्धिं दद्युः। कर्मानुष्ठानैः जायमानाः यज्ञाः सन्ति खलु, ते चित्तशुद्धिं दद्युः, हृदयशुद्धिं दद्युः। परन्तु ते साक्षात् ज्ञानं न यच्छन्ति, हृदयशुद्धिं यच्छन्ति। एतेन गीतां वा उपनिषदं वा यदा वयं शृणुमः श्रवणसमये एव अनुभवपर्यन्तं प्रापयन्ति, साक्षात् अनुभूतिः। केषाञ्चित् कर्पूरज्वालनमिव, कर्पूरं झटिति अग्निं गृह्णाति, तादृशाः अपि भवन्ति। केचन काष्ठमिव, आर्द्रं काष्ठं चेत् शोषण अनन्तरमेव अग्नौ स्थापयितुं शक्यते। एवं केषाञ्चित् प्रिपरेशन् साधना आवश्यकी भवति। केचन तु कदलीदण्डः इव अग्निस्पर्शं स्वीकर्तुमेव न शक्नुवन्ति, कदलीदण्डः स्वीकर्तुमेव न शक्नोति, पिसि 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 इति शब्दः भवति। काष्ठरूपेण परिवर्तनीयः, काष्ठं कर्पूररूपेण परिवर्तनीयं, तदा एव तत् ज्वलति। एतस्य ज्ञानस्य वैशिष्ट्यं वर्णयन् भगवान् उक्तवान्, एतत् ज्ञानं महापापिनमपि शुद्धं करोति। ज्ञाने यस्य रुचिः जाता ततोपि तं तदनन्तरं वयं तं पापी इति न वदामः। अन्यत्र भगवान् वदति, अपि चेत् सुदुराचारो भजते माम् अनन्यभाक् साधुरेव स मन्तव्यः सम्यक् व्यवसितो हि सः इति। अहं दुराचारी अस्मि, मया ईश्वरः प्राप्तव्यः इति लक्ष्यं प्राप्तं चेत् यदि सः सत्सङ्गं प्राप्नोति तर्हि सः साधुभिः सह साधूनाम् आवल्यां योजनीयः, साधुरेव स मन्तव्यः। किमर्थं? सम्यक् व्यवसितो हि सः, he has a noble decision to reach the goal, अतः सः बहु शीघ्रं प्राप्नोति। बहुधा वयं पश्यामः, कदाचित् महादुराचारिणः बहु परिवर्तनकारणेन महात्मानः भवन्ति, परन्तु सदाचारिणः कदाचित् प्रगतिं विना तत्रैव उपविशन्ति। तर्हि आचारः इति एकः मार्गः एव। आचारेण हृदयशुद्धिः भवति चेत् अग्रिमसोपाने ब्रह्मविद्या श्रोतव्या। अतएव भगवान् तद्विद्धि इति उक्तवान्। गत्वा शृणोतु, जानातु, विनयेन शृणोतु, परिप्रश्नेन। इतः परं परमपापी चेदपि जानातु, अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। श्रीरामकृष्णपरमहंसस्य एकः शिष्यः आसीत्, तस्य नाम गिरीश्चन्द्र घोष। एषः गिरीश्चन्द्र घोष वदति, मादृशः पापी अस्मिन् लोके भवितुमेव न शक्नोति। तादृशस्य मम उत्तरणमार्गः लब्धः चेत् अन्यः कः ईश्वरं प्राप्तुं न शक्नोति। मया पीतानां मद्यकूपीनाम् आवलिं करोमि चेत् एवरेस्ट् शिखरपर्यन्तं मद्यकूप्यः भवन्ति, तावद् मद्यं मया पीतं। महान् नाटककारः आसीत् सः। वयं बाह्यरूपेण पश्यामः, सः मद्यं पिबति वा, ताम्बूलं चर्वति वा, धूमपानं करोति वा, शीघ्रं लेबल् कुर्मः, एषः उत्तमः, एषः दुष्टः इति। भगवान् किं करोति? हृदयमेव पश्यन् भवति। भावग्राही जनार्दनः, तस्य अर्थः बहिः कथञ्चित् भवतु इति न, कदाचित् अवकरेषु रत्नं भवति। मनुष्यस्य अन्तरङ्गम् अवगन्तुं भगवतः लेबल् अन्यदेव। गिरीश्चन्द्र घोष बाह्यरीत्या बहु दुराचारी आसीत्, नाटककारः। सः चैतन्यलीला इति नाटकं करोति स्म बेङ्गाली भाषया।
नाटकं तेनैव लिखितं स्क्रिप्ट् सर्वं तस्यैव संविधानमपि तस्यैव डैरेक्शन् अपि तस्यैव तत् नाटकं द्रष्टुं तत्रत्याः वैष्णवाः सर्वे आगच्छन्ति सामान्यतया ते कुत्रापि न गच्छन्ति परन्तु एतस्य नाटकं द्रष्टुम् अश्रुपूर्णनेत्राः भवन्ति नाटकदर्शनेन एतादृशी कथा लेखनीया इत्युक्ते तस्मिन् कीदृशी भक्तिः स्यात् अतः तद् नाटकं द्रष्टुम् आगताः नाटकानन्तरं तं नमस्कर्तुं गच्छन्ति किञ्चित् अहङ्कारी चेत् नमस्कारं करोति सन्तोषेण स्वीकुर्यात् खलु परन्तु एषः एतदेकम् उपद्रवजनकं कार्यम् इति मतवान् तेषां पुरतः यदा सर्वे आगच्छन्ति एकां मद्यकूपीं स्थापयित्वा उपविशति ओपन्लि एव स्वस्य दुराचारं बहिः प्रदर्शयेत् गोपनं न कृतवान् उल्लोன்று வைத்து புறமொன்று பேசுவார் तदेव महत् चौर्यं रामकृष्ण परमहंसः गिरीशचन्द्र घोषस्य चैतन्यलीला नाटकं द्रष्टुम् आगतः एषः तु अभिमानी तदा रामकृष्ण परमहंसस्य भक्ताः आगत्य उक्तवन्तः श्रीरामकृष्ण परमहंसः आगतवान् भवान् स्वागतं कर्तुम् आगच्छतु किं वैशिष्ट्यं किं सः आगत्य नाटकं पश्यतु न न भवान् आगच्छति चेत् उत्तमम् अस्तु इति सः आगतवान् आगतः शकटतः यदा अश्वशकटात् अवतरति नमस्कारः करणीयः वा इति गिरीशचन्द्रघोषस्य मनसि संशयः तस्य संशयात् पूर्वमेव श्रीरामकृष्णपरमहंसः अश्वशकटात् अवतीर्य एवं नमनं कृतवान् सः एवं कृतवान् इत्यतः एतेन अपि एवं करणीयम् अभूत् पुनः अपि सः एवं कृतवान् इदानीं एतेन किं करणीयमिति न ज्ञायते पुनः अपि सः एवं कृतवान् श्रीरामकृष्णपरमहंसः इतोपि यदा नमनं कृतवान् तदा सः स्थगितवान् गिरीशचन्द्रघोषः सः वदति मम गुरुः नमस्कारं कृत्वा एव मम वशीकरणं कृतवान् मम पराजयं कारितवान् अनन्तरं तस्य भक्तः जातः दक्षिणेश्वरं प्रति यदा गतः तदा ज्ञातवान् तस्य नाटकं दृष्ट्वा श्रीरामकृष्णपरमहंसः एतस्मिन् रत्नम् अस्ति मद्यपानं परन्तु त्यक्तुं न सिद्धः दुराचारं त्यक्तुं न शक्तः उपदेशं करोति भवान् बलेन त्यजतु अहं भवते एकं मन्त्रं ददामि श्रीरामकृष्णपरमहंसः कस्मै अपि मन्त्रं न ददाति मन्त्रं ददामि मन्त्रजपं करोतु देव्याः प्रार्थनां करोतु सा रक्षति सः मन्त्रजपं कर्तुं न शक्नोमि तर्हि प्रातः उत्थाय कञ्चित् कालं रात्रौ कञ्चित् कालं जपतु प्रातःकाले एव अहं निद्रां करोमि रात्रौ सर्वं मम नाटकं भवति मया वाग्दानं कर्तुं न शक्यते अहं किमपि कर्तुं न शक्नोमि तदा श्रीरामकृष्णपरमहंसः उक्तवान् भवतः पवर् आफ् अटार्नी मह्यं ददातु अधिकारं मह्यं ददातु समर्पयतु तस्य महान् सन्तोषः एवम् एकः दायित्वं स्वीकर्तुं सिद्धः खलु इति दत्तवान् इति सः उक्तवान् परन्तु तद् अनन्तरमेव ज्ञातवान् कीदृश एक बृहत् वाग्दानं तेन कृतं सः सत्यवादी गिरीशचन्द्रघोष सत्यं न त्यजति श्रीरामकृष्णपरमहंसः वदति कलियुगे अन्यत् किमपि तपः करोति वा न वा सत्यकथनम् एकं तपः सत्यं न त्यजति चेत् पर्याप्तं जनकः अष्टावक्राय दत्तम् इति यदा उक्तवान् तदा समाधिं प्राप्तवान् इदानीं गिरीशचन्द्रघोष यदा मद्यं पातुं कूपीं स्वीकरोति तत्र श्रीरामकृष्णपरमहंसं पश्यति स्म अहं सम्यक् गृहीतः इति अनुभूतवान् एकदा आगत्य उक्तवान् मम मनसि केचन विचाराः सन्ति सः उक्तवान् भवतः मनः कुत्र अस्ति भवान् सर्वं मह्यं समर्पितवान् अस्ति भवतः इति किमपि नास्ति इदानीं भवतः विचाराः न सन्ति मनः नास्ति चिन्तनं नास्ति भवतः अधिकारः एव नास्ति उन्निष्टं यन्निष्टं स्वामी विवेकानन्दः एव वदति भक्तानां चरित्रे एतादृशम् एकम् उदाहरणं न दृष्टमेव परमदुराचारी जनः ऋषितुल्यः जातः स्वं पापी पापी इति वदन् एकवारं किम् अभवत् सः गङ्गायां स्नानं कर्तुम् अवतीर्णः पुनः उपरि आगतवान् पुनः अवतीर्णवान्
तदा तत्र समीपे उपविष्टः पृष्टवान्, किं भवान् अवतीर्य पुनः उपरि आगत्य पुनः गतवान्? तदा सः उक्तवान्, गङ्गायां स्नानं करोमि इति चिन्तयित्वा अवतीर्णवान्। तदा मम मनसि आगतम्, अहं तु श्रीरामकृष्णपरमहंसस्य भक्तः, मया किमर्थं गङ्गास्नानं करणीयम्, अहं पवित्रः इति उपरि आगतवान्। पुनश्च मम मनसि चिन्तनम् आगतं, गङ्गा बहूनां जनानां पापं स्वीकरोति, तां गङ्गाम् अहं मम स्नानेन पवित्रीकरोमि। मम भक्तिः तादृशी, गुरुभक्तिः, मम गुरोः प्रभावः तादृशः, तादृशः भाव, अहङ्कारः न, तस्य तादृशी भावना। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। ज्ञानाख्या नौका भवन्तं तारयति। ज्ञानम् इत्युक्ते थियरिटिकल् इंटेलेक्चुअल ज्ञानं न, ज्ञानम् इत्युक्ते आत्मसाक्षात्कारः, अहङ्कारनाशः। अहङ्कारनाश एव ज्ञानस्य स्वरूपम्। अरुள் विलासमे अहविनाशमे इन्ब विकासमे, तज्ज्ञानं सद्गुरोः समीपतः लभ्यते महावाक्यरूपेण। भवानेव ईश्वरः, भवानेव ब्रह्मवस्तु, भवतः अन्तः सदा यत् अहम् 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 इति स्फुरेत् तदेव आत्मस्वरूपम्। कुत्रापि गत्वा सहस्रशः लाइट इयर् दूरे विद्यमानं ग्रहं दृष्ट्वा आगच्छन्ति, परन्तु अस्य सर्वस्य द्रष्टारं न पश्यन्ति। एतस्य सर्वस्य द्रष्टारं न पश्यन्ति। द्रष्टा यः अस्ति तं त्यजन्ति। दूरे विद्यमानं ग्रहं सर्वं पश्यन्ति। वेदान्तः किं करोति? द्रष्टारमरेकेन विजानीयात्, एतं द्रष्टारं प्रदर्शयति। सर्वदृष्टीनां द्रष्टृरूपेण विद्यमानं स्वं प्रदर्शयति। एवं प्रदर्शयति चेत् मननं करणीयं। मननं किम्? अहम् इत्यस्य निरन्तरम् अत्यागः आन्तरमननम्। अन्यविषयाणाम् अभावे यदा सः अहम् इत्येतत् प्रकाशते तत् निदिध्यासनम्। एतत् कृतं चेत् सर्वे कलङ्काः अन्तस्तात् निवारिताः भवन्ति। एतं भगवान् वदति ज्ञानाख्यः अग्निः इति। अन्तः विद्यमाना सा अहम् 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 इति स्फूर्तिः। पूर्वम् उक्तवान् ब्रह्म कर्म समाधिः, सः अग्निः। ब्रह्मयज्ञाय विद्यमानः अग्निः अस्मासु एव अस्ति। सा अहं स्फूर्तिरेव अग्निः। तत्रैव अस्माभिः होमः कर्तव्यः। सोऽहमस्मि अहमेवाहमस्मि मां जुहोमि स्वाहा। अघमर्षणं वयं कुर्मः, पापनाशनं। वेदः एव वदति मां मयि जुहोमि इति वेदः वदति। सः अग्निः कः? अहम् इत्येषः बोधः। तस्य बोधस्य ज्ञानेन तस्मिन् बोधे कर्माणि भस्मसात् भवन्ति। एतं विषयमेव भगवान् अग्रिमेण श्लोकेन वदति। 37तमः श्लोकः वदामः। यथैधांसि समिद्धोऽग्निः, यथैधांसि समिद्धोऽग्निः, यथैधांसि समिद्धोऽग्निः, भस्मसात् कुरुतेऽर्जुन, भस्मसात् कुरुतेऽर्जुन, भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि, ज्ञानाग्निः सर्वकर्माणि, ज्ञानाग्निः सर्वकर्माणि, भस्मसात् कुरुते तथा, भस्मसात् कुरुते तथा, भस्मसात् कुरुते तथा। यथा येधांसि, येधः इत्युक्ते काष्ठं, येधांसि बहुवचनं, येधः येधांसि काष्ठानि, इन्धनानि। समिद्धः अग्निः, सम्यक् इद्धः, प्रज्वलन् अग्निः, समिद्धः अग्निः। यथा येधांसि
प्रज्वलन् अग्निः यथा काष्ठानि भस्मसात् कुरुते भस्मीकरोति तद्वदेव ज्ञानाग्निः ज्ञानमेव अग्निः ज्ञानाग्निः सर्वकर्माणि अपि सर्वाणि अपि कर्माणि कर्म त्रिविधम् इति वयं दृष्टवन्तः प्रारब्धम् आगामि सञ्चितम् अत्र सञ्चितम् इति इदानीं फ्रूइशन् मध्ये अनागत्य कारणशरीरे निहितानि प्रीडिस्पोसिशन्स् सञ्चितकर्माणि वासनाः आगामी इति भविष्यकाले यानि कर्माणि कुर्मः तदर्थं विद्यमान अर्जस् आगामी तद् मुख्यतया अस्माभिः निवारणीयं प्रारब्धम् इति अधुना अनुभवे आगतम् आरब्धं प्रकर्षेण आरब्धम् अनुभवे आगतं फोर्सफुली इट हैज स्टार्टेड ऑपरेटिंग इन अवर लाइफ तद्विषये किमपि कर्तुं न शक्नुमः इति कर्माणि प्रारब्धकर्माणि एवं त्रीणि कर्माणि सन्ति कर्माणि इति भगवान् उक्तवान् परन्तु भगवान् किं वदति इत्युक्ते ज्ञानम् इत्याख्यः अग्निः त्रीण्यपि कर्माणि भस्मीकरोति प्रारब्धं कर्मापि भस्मीकरोति आगामि कर्मापि भस्मीकरोति सञ्चितकर्मापि भस्मीकरोति कथं प्रारब्धकर्म भस्मीकरोति बहूनाम् अवगमनं न भवति श्रवणे ज्ञानिनः अपि प्रारब्धमस्ति जीवन्मुक्तस्यापि प्रारब्धमस्ति इति वक्तारः भवन्ति आचार्याः किं वदन्ति इत्युक्ते जीवन्मुक्तस्य प्रारब्धं तु द्रष्टुः प्रारब्धमेव यः पश्यति तस्य प्रारब्धमेव जीवन्मुक्तस्य प्रारब्धं द्रष्टा यः अस्ति स एव ज्ञानिनः प्रारब्धं पश्यति जीवन्मुक्तः न जानाति इति शरीरम् अस्ति इत्येव न जानाति शरीरस्यैव खलु प्रारब्धं कथम् इत्युक्ते एकम् उदाहरणं वदति गोः कण्ठे स्रगिव इति उदाहरणं दर्शयति गोपूजा समये धेनोः कण्ठे माल्यार्पणं कुर्वन्ति काश्चन धेनवः किं कुर्वन्ति कण्ठे मालां धृत्वा अटन्त्यः भवन्ति तस्याः धेनोः अभिमानः भवति वा मम कण्ठे मालामर्पितवन्तः इति केषुचिदेव दिनेषु मालातः पुष्पाणि सर्वाणि पतितानि भवन्ति अनन्तरं केवलं तत्र मालायाः सूत्रं धृत्वा अटन्ती भवति धेनुः अनन्तरं चिन्तयति वा एषा माला नष्टा जाता नूतनमाला धरणीया इति चिन्तयति वा छिन्ना भवति चेदपि न जानाति भग्ना भवति चेदपि न जानाति एवमेव ज्ञानस्थितौ विद्यमानः शरीरम् अस्ति वा गतं वा इत्यपि न जानाति कपिलभगवान् वदति देहञ्च नश्वरम् अवस्थितम् उत्थितं वा सिद्धो न पश्यति यतो अध्यगमत् स्वरूपं दैवाद् अपेतम् उत दैववशात् दैवाद् अपेतम् उत दैववशात् उपेतं वासो यथा परिकृतं मदिरामदान्धः इति भागवतं किम् उदाहरणं ददाति इत्युक्ते यः सम्यक् मद्यं पीतवान् सः यथा शरीरे वस्त्रं धृतमस्ति वा नास्ति वा इति यथा न जानाति तथैव यस्य ज्ञानाख्यः उन्मादः जातः लहरी जाता सः शरीरम् अस्ति वा न वा इति न जानाति सादृशी स्थितिः अतः शरीरस्य प्रारब्धमपि तं न बाधते आगामी सञ्चितं सर्वम् अन्तस्तादेव दग्धं भवति रमणमहर्षेः समीपम् एकः पृष्टवान् कर्मद्वयमेव खलु अपगच्छति तृतीयं प्रारब्धं कर्म कथम् अपगच्छेत् इति पृष्टे तस्य उत्तरं किं ददाति इत्युक्ते रमणमहर्षिः एकस्य मनुष्यस्य पत्नी त्रयम् आसीत् सः मृतवान् मरणानन्तरं द्वे महिले वैधव्यं प्राप्तवत्यौ इत्युक्ते तत् कथं साध्यं तिस्रः अपि वैधव्यं प्राप्नुवन्ति इत्येव खलु भवति लोकनियमः एवमेव सः अहङ्कारः गतः चेत् सर्वाण्यपि कर्माणि दग्धानि भवन्ति भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते च अस्य कर्माणि तस्मिन्
दृष्टे परावरे सर्वाणि कर्माणि भस्मसात् कुरुते भगवतः एव प्रमाणभूता वाक् कर्माणि भस्मसात् कुरुते कर्मादि कट्टविळ सर्वविधाः ग्रन्थयः अपि पतन्ति एवं ज्ञानम् एतं जीवं परमशुद्धं करोति ज्ञानेन यथा कश्चन जीवः शुद्धः स्यात् तथा अन्येन केनापि मार्गेण सः शुद्धः न भवति एतं विषयमेव भगवान् वदति अग्रिमवर्गे वयम् अवशिष्टान् श्लोकान् अपि समाप्य चतुर्थाध्यायस्य समापनं कुर्मः अग्रे पञ्चमाध्यायस्य प्रारम्भम् अपि वयं करिष्यामः अत्र वयं स्थगयामः ओम शांति शांति शांतिः हरिः ओम तत्सत् श्रीरामकृष्णार्पणमस्तु धन्यवादः महोदय। यदि अस्माकं कोऽपि संशयः अथवा प्रश्नः वर्तते चेत् हस्तम् उन्नयतु, हैंड रैज कुर्वन्तु। नो चेत् सन्देहं प्रेषयन्तु sbgeetamritam@gmail.com। अधुना वयं शान्तिमन्त्रेण अस्माकं वर्ग समापनं कुर्मः। वयं पुनः अग्रिमबुधवासरे प्रातःकाले 6:30 मिलामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।